जय माता दी प्रिय दर्शकों आज की वीडियो में हम आपको पढ़ाने जा रहे हैं दुर्गा सप्तशती का आठवां अध्याय पहले के सात अध्याय में आपको बता चुका हूँ अगर आप नहीं देख पाए तो नीचे डिस्क्रिप्शन में आपको लिंक मिल जाएंगे वहाँ जा करके के आप बाकी के अध्याय पढ़ सकते हैं आज हम आठवां अध्याय आपको पढ़ाने जा रहे हैं संपूर्ण दुर्गा सप्तशती रुद्राष्टाध्यायी और बहुत सारे पूजा मंत्र इसी चैनल पर आपको बड़ी सरलता के साथ सिखाए जाते हैं इसलिए हमारे यूट्यूब चैनल कर्मकांड सीखें को जरूर सब्सक्राइब कर लीजिए वीडियो को लाइक कीजिएगा कमेंट बॉक्स में जय माता दी जरूर लिखिएगा साथ में घंटी के निशान को जरूर दबाएँ इससे फ़ायदा रहेगा जब भी हम वीडियो यूट्यूब पर अपलोड करेंगे तो आपको उसकी सूचना मिल जाएगी ये ध्यान है आठवें अध्याय का कैसे पढ़ेंगे पहले मैं एक एक अक्षर करके बोलूँगा फिर पूरा मंत्र बोल के बताऊँगा ताकि आप को बोलने पढ़ने में बिल्कुल सरलता रहेगी कैसे पढ़ेंगे ओम अरुणाम करुणाम तरंगिताक्षी पासांग कुश बाण बाणचापहस्ताम अणिमादिभिरावृताम मयूखई रह विभावये भवानी कैसे बढ़ेंगे ओम अरुणा करुणा तरंगिताक्षी धृतपाशाकुशबाणचापहस्ता अणिमादिभिरावृता मयूख रहमित्येव विभावये भवानी ओम ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षैतेस्व सुरेश्वरः चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षैतेष्व सुरेश्वरः ततः कोपपराधीन् चेताः शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः ततः कोपपराधीन् चेता शुम्भं प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य स्व सर्वबलैर्देत्याः षडशीतिरुदायुधा कम्बूनां चतुरशीतिर्निर्यातु स्वबलैर्वृताः अद्य सर्वबलैर्देत्याः षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यातु स्वबलैर्वृताः कोटिवीर्याणि पञ्चाश दसुराणां कुलानि वै शतं कुलानि दौम्राणां निर्गच्छन्तु ममाज्ञया कोटिवीर्याणि पञ्चाश दसुराणां कुलानि वै शतं कुलानि दौम्राणां निर्गच्छन्तु ममाज्ञया कालका दौर्हृदा मौर्याकालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम कालकादौर्हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्या सुरपतिः शुम्भोभैरवशासनः निर्जगाम महासे सैन्य सहस्रैर्बहुभिर्वृतः इत्याज्ञाप्या सुरपतिः शुम्भोभैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं जास्वनैः पूरयामास गगनान्तरम् आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं जास्वनैः पूरयामास धरणीगनान्तरम् तता सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृह्यत तता सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तन्नादमम्बिका चोपबृह्यत धनुर्जासिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना धनुर्जासिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तं निनादमुपसृत्य दैत्यसैन्यैश्चतुर्दिशं देवी सिंहस्तथा काली सरोसैः परिवारिता तं निनादमुपसृत्य दैत्यसैन्यश्चतुर्दिशं देवी सिंहस्तथा काली सरोसैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवाया मरसिंहानां मतिवीर्यमतिवीर्यबलान्विताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषां भवाया मरसिंहानां मतिवीर्यबलान्विताः ब्रह्मेशगुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः ब्रह्मेशगुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तदृपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथाभूषणवाहनं तद्वदेव हि तच्छक्ति रसुरान् योद्धुमाययौ यस्य देवस्य यद्रूपं यथाभूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्दुमाययौ हंसयुक्तविमानाग्रे साक्षशुत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि साभिधीयते हंसयुक्तविमानाग्रे साक्षशूत्रकमण्डलोः आयाता ब्रह्मण शक्तिर्ब्रह्मणि साभिधीयते माहेश्वरी त्रिशूल वरधारिणी महाहिवलया प्राप्ता चन्द्ररेखाविभूषणा माहेश्वरी ऋषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखाविभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धूमव्याययो दैत्या नम्बिका नम्बिकागुहरूपिणी कौमारीशक्तिहस्ता च मयूरवरवाहना योद्धुमव्याययौ देत्या गुहरूपिणी तथैव वैष्णवीशक्तिगरुडोपरि संस्थिता शङ्खचक्रगदासार्गसार् खड्गहस्ताभ्युपाययौ तथैव वैष्णवीशक्तिर् गरुडोपरि संस्थिता खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं या बिव्रतो हरिः शक्तिः साप्याययौ तत्र वाराहिं बिव्रतिं तनुं यज्ञवाराहमतुलं रूपं या बिव्रतो हरेः शक्तिसाप्याययौ तत्र वाराहीं बिव्रतीं तनुं बिव्रतीनुं नारसिंही नृसिंहस्य सदृशं वपुः प्राप्ता तत्र नृसिंहस्य नारसिंहीनृसिंहस्य सदृशं वपुः प्राप्ता तत्र षटाक्षेपक्षिप्तनक्षत्रसङ्घतिः वज्रहस्ता तथैवेन्द्रि गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा सक्रस्तथैवशा वज्रहस्ता तथैवेन्द्रि गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा सक्रस्तथैव सा ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यतामसुरा शीघ्रं मम प्रीत्या चण्डिकां तत परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यतामसुरा शीघ्रं मम प्रीत्या चण्डिका ततो देवी देवीशरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिकाशक्तिरत्युग्रा शिवाशतनिनादिनी ततो देवी देवीशरीरात्तु विनिष्क्रान्तादिभीषणा चण्डिकाशक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह् मपराजिता दूतत्वं गच्छ भगवन् पार्श्वं सुम्भनिशुम्भयोः सा चाहधूम्रजटिलमीशानमपराजिता दूत दूतत्वं दूतत्वं गच्छ भगवन् पार्श्वं सुम्भनिशुम्बयोः ब्रूहि शुम्भं निशुम्भं च दानवावतिगर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः ब्रूहि सुम्बं निशुम्बं च दानवावतिगर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवा सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत त्रैलोक्यमिन्द्रो लभतां देवासन्तो हविर्भुजः यूयं प्रयात पातालं यदि जीवि यदि जीवितुमिच्छत बलावले पादथ चेद भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छिवा पिषिते पिशितेन वा बलावलेपादथ चेद भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छिवा पिषितेन वा यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन्स् तत सा ख्यातिमागता यतो नियुक्तौ दौत्येन तया देव्या शिवा स्वयं शिवदूतीति लोकेऽस्मिंस्तत सा ख्यातिमागता तेऽपि श्रुत्वा देव्या सर्वाख्यातं महासुराः तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातं महासुराः अमरसा पूरिता जगमुर यत्र जगमुर्यत्र स्थिता अमरसा पूरिता जगमुर यत्र जगमुर्यत्र कात्यायनिस्थिता ततः प्रथममेवाग्रे सरसकृष्टिवृष्टिभिः ववरसुरुद्तामरसास्तां देवी मम रारयः अमरसा पूरिता यत्र कात्यायनिस्थिता ततः प्रथममेवाग्रे सरसक्तृष्टिवृष्टिभिः ववरसोरुद्धतामरसास्तामदेवीममरारयः सा च तान् प्रहितान् बाणान् चूलशक्तिपरश्वधान् चिच्छेदलीलयाद् मात धनुर्मुक्तैर्महेशुभिः सा च तान् प्रहितान् बाणान् शूलशक्तिपरश्वदान् चिच्छेदलीलयादमात धनुर्मुक्तैर्महेशुभिः तस्या, तस्या तस्याग्रस्तथा काली <coughs> शूलपातविदारितान् विदारितान् खट्वाङ्गपोथिताश्चारीन् कुर्वन्ति व्यचरत्तदा तस्याग्रस्तथा काली शूलपातविदारितान् खट्वाङ्गपोतिताश्चारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेप हतवीर्यान् हतौ जसः ब्रह्माणि चाकरोन् शत्रून् येन येन स्म कमण्डलुजलाक्षेप हतवीर्यान् हतौ जशः ब्रह्माणि चाकरोन् शत्रून् येन येन स्मधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जगानकौमारी तथा शक्त्यातिकोपना माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जगान कौमारी तथा तथाशक्त्यातिकोपना ऐन्द्रिकुलिशपातेन शतसो दैत्यदानवाः पेतुर्विदारितापृथिव्यां हृदिरोगप्रवर्षिणः ऐन्द्रीकुलिशपातेन शतसो दैत्यदानवाः पेतुर्विदारितापृिव्यां हृदिरोगप्रवर्षिणः तुण्डप्रहारविध्वस्ता द्रष्ट्राग्रक्षतवक्षसः वाराहमूर्त्या न्यपतश्चक्रेण च विदारिताः तुण्डप्रहारविध्वस्ता द्रष्ट्राग्रक्षतवक्षसः वाराहमूर्त्या न्यपतश्च चक्रेण च विदारिताः नखैर् विदारिताश्चान्यान् भक्षयन्तीमहासुरान् नारसिंही चचाराजौ नादापूर्णदिगम्बरा नखैर्विदारिताश्चान्यान् ना भक्षयन्ति महासुरान् नारसिंहीं च चचाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्यविदूषिताः पेतुः पृथिव्यां पतिताश्च तांश्च खादात् सातदा चण्डाट्टहासैरसुराः शिवदूत्यविदूषिताः पेतुः पृथिव्यां पतिताश्च तांश्च खादात् सातदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्यूपायैर्विविधैर्नेसुरदेवारिसैनिकाः इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्यूपायैर्विविधैर्नेशुरदेवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान्मातृगणार्दितान् योद्धुमव्याययौ क्रुद्धो रक्तबीजो महासुरः पलायनपरान् दृष्ट्वा दैत्यान्मातृगणार्दितान् योद्धुमव्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति समुत्पततिमेदिन्यां तत्प्रमाणस्तदासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति समुत्पततिमेदिन्यां तत्प्रमाणस्तदासुरः युयुधेशगदापाणि रीन्द्रशक्त्या महासुरः स्ववज्रेण रक्तबीजमताडयत् युदेशगदापाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रिस्वज्रेण रक्तबीजमताडयात् कुलिसेनाहतस्यासु बहुशुश्रावशोणितं समुत्तस्थुस्ततो योद्धास्तद्रूपास्तत्पराक्रमः कुलिसेनाः तस्यासु बहुशुश्रावशोणितं समुत्तस्थुस्ततो योद्धास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः यावन्त पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तपुरुषा जातास्तद्वीर्यबलविक्रमा ते चापि युदुस्तत्र पुरुषारक्तसम्भवाः समं मातृविरत्युग्रशस्त्रपातादिभीषणम् ते चापेयुदुस्तत्र पुरुषारक्तसम्भवाः समं मातृभिरत्युग्रस्रपातादिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं ततो जाता सहस्रसः पुनश्च वज्रपातेन छतमश्च शिरो यदा भवाह रक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेण बीजगानः गदया ताडयामास इन्द्रितमसुरेश्वरं वैष्णवी समरे चैनं चक्रेण बीजगानः गदया ताडयामास ऐन्द्रितमसुरेश्वरम् वैष्णवीचक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणै महासुरैः वैष्णवीचक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं शक्त्या जघानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्य सर्वा एवाहनत्पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः स चापी गदया दैत्य सर्वा एवाहनत्पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्या हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तोऽघस् तेना सुराः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तोऽघस्तेना सञ्चतसोऽसुराः रसुरैः सकलं जगत् व्याप्तमासीत्ततो देवा भयमा जगमुरुत्तमं तैश्चासुरासृक्सम्भूतैरसुरैशकलं जगत् व्याप्तमासीत्ततो देवा भयमाजगमुरुत्तमं तान् विसन्नान् सुरान् दृष्ट्वा चण्डिका प्राहसत्वरा उवाच उवाचकालीं चामुण्डे विस्तीर्णं वदनं कुरु तान् विषन्नान् सुरान् दृष्ट्वा चण्डिकाप्राहसत्वरा उवाचकालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दुप्रतीच्छ त्वं वक्त्रेणानेन वेगिना वेगिना मच्छस्रपातसम्भूतान् महासुरान् रक्तबिन्दो वक्त्रे रक्त महासुरान। रक्त वक्त्रेणानेन वेगिना भक्षयन्ति चरणे भक्षयन्ति चरणे तदुत्पन्ना पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्षयन्ति चरणे तदुत्पन्नान् महासुरान् एवमेष सयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्यंशन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतं भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्यंशन्ति चापरे न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतं मुखेन काली कालीजगृहे रक्तबीजस्य शोणितं ततो ततोऽवा जगन्नाथ गदया तत्र चण्डिकां मुखेन काली कालीजगृहे रक्तबीजस्य शोणितं ततो सा वा जग जगानाथ गदया तत्र चण्डिकां न चास्या वेदनां चक्रे गदा पातोल्पिकामपि तस्या हतस्य देहात्तु बहुसुस्रावशोणितं न चास्या वेदनां चक्रे गदा पातोल्पिकामपि तस्या हतस्य देहात्तु बहुसुस्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता येष्या रक्तपातान् महासुराः यतस्ततस्तवक्त्रेण चामुण्डा सम्प्रतिच्छति मुखे समुद्गता येष्या रक्तपातान् महासुराः <coughs> तांश्च खादाथ चामुण्डा पपौ तस्य च शोणितम् देवीशूलेन वज्रेण बाणीरसिभिरिष्टिभिः तांश्च खादाथ चामुण्डा पपौतस्य च शोणितं देवीशूलेन वज्रेण जगान रक्तबीजं तं चामुण्डापीतशोणितं समपपातमहीपृष्ठे सङ्गसमाहतः जगानरक्तबीजं तं चामुण्डा पीतशोणितं शपपातमहीपृष्टे नीर नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हसमतुलमवापुस्त्रिदशा नृप तेषा मातृगणो जातो न नर्ता श्रृमदुद्धतः तेषा मातृगणो जातो न नर्ता श्रृङ्मदुद्धतः ॐ जय जय श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये रक्त वदो वधो नामाष्टमोत्सव श्री जगदम्बार्पण मस्तु तो ये था दुर्गा सप्तती का आठवां अध्याय ऐसे ही मंत्र सीखने के लिए हमारे इस कर्मकांड सीखे यूट्यूब चैनल को जरूर सब्सक्राइब करें वीडियो को लाइक करें कमेंट बॉक्स में जय माता दी जरूर लिखें आगे की वीडियो प्राप्त करने के लिए हमारे घंटी के निशान को जरूर दबाएं इससे फ़ायदा रहेगा जब भी हम वीडियो यूट्यूब पर अपलोड करेंगे तो उसकी सूचना आपको मिल जाएगी वीडियो देखने के लिए आपका बहुत बहुत धन्यवाद